अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सर्वेभ्यो नमांसि। महाकाव्यव्याख्यानमालायाम् अद्य दिवसीय उपाख्याने कुमारसम्भवमहाकाव्यस्य प्रथमसर्गस्य 3 श्लोकाः सम्प्रति प्रतिपाद्यन्ते। तत्र 13 श्लोकः विद्यते। लाङ्गूलविक्षेपविसर्पिशोभैः इतस्ततश्चन्द्रमरीचिगौरैः यस्यार्थयुक्तं गिरिराजशब्दं कुर्वन्ति बालव्यजनैश्चमर्यः इति। लाङ्गूलविक्षेपविसर्पिशोभैः इतस्ततः चन्द्रमरीचिगौरैः यस्य अर्थयुक्तं गिरिराजशब्दं कुर्वन्ति बालव्यजनैः चमर्यः इति अस्य श्लोकस्य पदविभागो विद्यते। चमर्यः अर्थात् चमरीमृगाः। चमर्यः यस्य हिमालयस्य गिरिराजशब्दं, हिमालयस्य कृते गिरिराजशब्दः प्रयुज्यते इति सर्वेपि जानन्ति। हिमालयो नाम नगाधिराजः इति प्रागेव कविनैव उक्तत्वात् नास्ति अत्र कश्चन सन्देहः। तस्मात् हिमालयस्य यः गिरिराज इत्याख्यः शब्दो विद्यते तं गिरिराजशब्दम् अर्थयुक्तं कुर्वन्ति, अर्थेन सहितं कुर्वन्ति, सार्थकं कुर्वन्ति इत्यर्थः। के कुर्वन्ति? चमर्यः कुर्वन्ति। कथं कुर्वन्ति, केन साधनेन कुर्वन्ति इति जिज्ञासायां लाङ्गूलविक्षेपविसर्पिशोभैः इतस्ततः चन्द्रमरीचिगौरैः बालव्यजनैः कुर्वन्ति इत्यर्थः। बालव्यजनैः कुर्वन्ति इति तु प्रधानं वाक्यं। तस्मात् अन्वये प्रधानं वाक्यं तु एवं विद्यते। चमर्यः यस्य हिमालयस्य गिरिराजशब्दं बालव्यजनैः अर्थयुक्तं कुर्वन्ति। बालव्यजनानि कीदृशानि सन्ति इति जिज्ञासायां विशेषणद्वयं समुपस्थापितं कालिदासेन। अस्तु तावत् किं तावत् बालव्यजनम् इति चेत् कथं वा अस्ति एतानि बालव्यजनानि इति चेत् लाङ्गूलविक्षेपविसर्पिशोभैः याः चमरीमृगाः सन्ति, एताः चमरीमृग्यः स्वकीयैः पुच्छैः घनिष्ठो भवति तासां पुच्छं, ताभिः चमरीभिः स्वकीयैः पुच्छैः पुच्छस्थ केशैः इत्यर्थः, रोमभिः इत्यर्थः। लाङ्गूलानां विक्षेपणं प्रसरणं, पुच्छस्य प्रसरणेन विसर्पि प्रकाशकारी, किं प्रकाशयति? शोभा, काचन अलौकिकी शोभा तत्र प्रतिभाति। कदा प्रतिभाति इति चेत् चमरीमृगाणां पुच्छानां विक्षेपणे, चमरीमृगाः यदा स्वकीयं पुच्छं विक्षेपयन्ति, इतस्ततः कुर्वन्ति, तदा तेन कर्मविशेषेण अथवा तया क्रियया काचन अलौकिकी शोभा बहिरायाति। तादृशशोभायुक्तैः बालव्यजनैः, बालदण्डैः इत्यर्थः। अपि च कीदृशानि इति चेत् इतस्ततश्चन्द्रमरीचिगौरैः, इतस्ततः सर्वत्र व्याप्तानि इत्यर्थः, समन्ततः इत्यर्थः। चन्द्रमरीचिगौरैः अर्थात् चन्द्रस्य मरीचिः किरणानि, चन्द्रस्य मरीचिवत्, चन्द्रस्य किरणवत् गौरैः धवलैः शुभ्रैः इत्यर्थः। अत्र चन्द्रमरीचिगौरैः इति विशेषणदानं किमर्थं कृतम् इति चेत् श्वेतत्वं प्रतिपादयितुं कृतम्। यद्यपि राज्ञां चामरव्यजनं भवत्येव, चामरग्रहणमेव तस्य राजत्वं सूचयति, तथापि न केवलं विद्यमानत्वेन तस्य राजत्वम्, अपि तु चामरस्य वीजनमपि तत्र सञ्जायते इति प्रदर्शनार्थं लाङ्गूलविक्षेपविसर्पिशोभैः इत्यत्र क्रियाविशेषणत्वेन उपन्यासः कालिदासेन विहितः। अपि च सन्ति बहुविधाः
चामराः तथापि यदेतत् श्वेतचाम्रं विद्यते, श्वेतच्छत्रं, श्वेतध्वजः, श्वेतपताका, श्वेतदण्डः, एवं श्वेतवर्णकस्य छत्रादिकस्य सम्पदः राज्ञाम् महत्वात् अत्र हिमालयस्य यत् गिरिराजशब्दो विद्यते तं गिरिराजशब्दम् एताः चमर्यः कथं सार्थकं कुर्वन्ति इति चेत् तस्य अधिराजत्वं विद्यते खलु। नगाधिराजः इति शब्दः प्रयुक्तः कालिदासेन, तं नगाधिराजशब्दम् उपपादयितुम् अस्मिन् श्लोके तेन श्वेतचामरत्वं प्रदर्शयितुं चन्द्रमरीचिगौरैः बालव्यजनैः इति विशेषणं प्रदत्तम् इति अत्र अवगन्तव्यम्। बालव्यजनैः अर्थात् चामरैः इत्यर्थः। चामराणां गौरत्वं, शुभ्रवर्णत्वम् इतोप्यतिशयेन शोभाम् आवहति, इतोप्यतिशयेन तस्य हिमालयस्य अधिराजत्वं द्योतयति इति अत्र अवगन्तव्यम्। अस्तु तावत् एवं हिमालयस्य नगाधिराजत्वं सम्यक्तया प्रतिपाद्य अग्रे यत्रांशुकाक्षेपविलज्जितानां यदृच्छया किं पुरुषाङ्गनानां दरीगृहद्वारविलम्बिबिम्बास्तिरस्करिण्यो जलदा भवन्ति इति कथितम्। यत्र अंशुकाक्षेपविलज्जितानां यदृच्छया किं पुरुषाङ्गनानां दरीगृहद्वारविलम्बिबिम्बाः तिरस्करिण्यः जलदाः भवन्ति। यत्र यस्मिन् हिमालये अंशुकाक्षेपविलज्जितानां किं पुरुषाङ्गनानां जलदाः तिरस्करिण्यो भवन्ति। यत्र किं पुरुषाङ्गनानां जलदाः तिरस्करिण्यो भवन्ति इति तु प्रधानं वाक्यम्, अन्यत् सर्वं विशेषणं विद्यते। यस्मिन् हिमालयपर्वते जलदाः अपि, यतोहि हिमालयस्य अनेन औन्नत्यं प्रतिपाद्यते। एतावत् उन्नतः हिमालयः यत् मेघाः अपि, जलदाः अपि, वारिवाहाः अपि तत्र विश्रान्तिं प्राप्नुवन्ति हिमालयपर्वते इत्यर्थः। तस्मात् यस्मिन् हिमालयपर्वते जलदाः न केवलं विश्रान्तिमाप्नुवन्ति अपि तु किमपि कार्यमपि कुर्वन्ति। किं तत् कार्यविशेषम् इति चेत् आह तिरस्करिण्यः भवन्ति। तिरस्करिणी अर्थात् जवनिका इत्यर्थः। प्रतिसीरा जवनिका स्यात्तिरस्करिणी च सा इति अमरकोशः इति मल्लिनाथेन कथितम्। तस्मात् अत्र जवनिकारूपेण ते आचरन्ति इत्यर्थः। न तु ते जवनिकाः, न मेघाः कदापि जवनिकाः, तेषां न तादृशं स्वरूपं विद्यते यद् तेषां कृते, मेघानां कृते जवनिकात्वम् आरोपयितुं शक्नुमः। तथापि अत्र आरोप्य कथ्यते इति कवेः प्रतिभाविशेषं द्योतयति। तस्मादेव अत्र परिणामाख्यो अलङ्कारः। परिणामः क्रियार्थश्चेद्विषयी विषयात्मना, विषयिणः विषयात्मना परिणामः अत्र विहितः। किमर्थं विहितः? क्रियार्थः, क्रियासम्पादनार्थम् इत्यर्थः। किं तत् कार्यविशेषं सम्पादयितुम् एतादृशी कल्पना कविना विरचिता इति चेत् आह केषां कृते तिरस्करिण्यो भवन्ति जलदाः इति चेत् किं पुरुषाङ्गनानां, किं पुरुषस्त्रीणां, किन्नरस्त्रीणाम् इत्यर्थः। किन्नरस्त्रीणां कृते एते मेघाः हिमालये जवनिकात्वेन, जवनिका भूत्वा अथवा जवनिकावद् आचरन्ति इत्यर्थः। कथम्? अत्र सम्प्रति विशेषणेन इदं प्रतिपादयति। कीदृशानां किं पुरुषस्त्रीणां, कीदृशानां किन्नरस्त्रीणाम् इति चेत् उक्तम् अंशुकाक्षेपविलज्जितानाम्। अंशुकं वस्त्रं, वस्त्राणाम् आक्षेपेण, परिहारेण, निर्वस्त्रतया ते विलज्जिताः। सुरतक्रीडायां दरीगृहेषु, विशेषेण दरीगृहेषु अर्थात् गुहासु, हिमालयस्य गुहासु एताः किन्नरस्त्रियः स्वकीयैः प्रियतमैः सह सम्भोगकर्मणि निरताः सत्यः तदा तस्मिन् काले नवोढात्वेन,
नूतनमेव विवाहः सञ्जातः, तस्मात् तेषां लज्जा विशेषेण विद्यते। तदा अंशुकाक्षेपेण वस्त्रापहरणेन, प्रियतमेन विहितं वस्त्रापहरणं यद्विद्यते तेन प्रियतमविहितवस्त्रापहरणेन विलज्जिताः सन्त्यः एताः किन्नरस्त्रियः याः सन्ति, तासां किन्नरस्त्रीणां प्रियतमविहितवस्त्रापहरणविलज्जितानां लज्जाम् अनुभूतानां किन्नरस्त्रीणां कृते एते मेघाः तिरस्करिण्यो भवन्ति, अर्थात् जवनिकाः भवन्ति। तेषां लज्जामपि परिहरन्ति। कथं परिहरन्ति इति चेत् दरीगृहद्वारविलम्बिबिम्बाः। दर्यां तदा एव ओषधीनां ज्योतिः प्रविशति यदा द्वारम् उद्घाटितं विद्यते। यदि द्वारं पिहितं भवति चेत् तदा ज्योतिरपि अन्तः प्रविष्टं न भवति। यतोहि प्रागेव उक्तं यत् हिमालये याः दिव्यौषधयः सन्ति तेषां ज्योतिषः दरीगृहेषु निषक्तभासः इति प्रागेव कालिदासेन कथितं। दरीगृहोत्सङ्गनिषक्तभासः यत्र ओषधयो भवन्ति अतैलपूराः सुरतप्रदीपाः भवन्ति इति। सुरतक्रीडायां प्रदीपवदाचरन्ति एताः ओषधयः, किन्तु तासां स्त्रीणां कृते तत्र लज्जादिकं नास्ति, याः विदग्धाः सन्ति। या खलु नवोढा कन्या विद्यते, किन्नरस्त्री विद्यते, तस्याः कृते तु लज्जा भवत्येव आदौ। तस्मात् तासां नवोढानामपि लज्जापरिहाराय अस्ति कश्चन उपायः हिमालयस्य समीपे। कस्तावत् तत्र उपायः इति चेत्, ये खलु मेघाः भवन्ति विश्रान्त्यर्थं हिमालये वसन्ति, ते मेघाः दरीगृहद्वारविलम्बिबिम्बाः, न प्रतिबिम्बिताः अपि तु बिम्बाः, अर्थात् स्वयमेव विलम्बन्ते, आलम्बनं कुर्वन्ति। कुत्र विश्रमन्ति एते मेघाः इति चेत् दरीगृहद्वारेषु विलम्बिबिम्बाः। येषां बिम्बानि येषां मेघानां बिम्बानि दरीगृहद्वारेषु अर्थात् गुहाद्वारेषु विलम्बन्ते, अवलम्बन्ते, तेषां मेघानाम् अत्र विशेषणं दत्तं। तादृशाः मेघाः इति अर्थः। दरीगृहद्वारविलम्बिबिम्बाः जलदाः इति अर्थः। दरीगृहद्वारि विलम्बितवन्तः विलम्बिबिम्बं येषां ते विलम्बिबिम्बाः इत्यर्थः। विलम्बिनो बिम्बाः येषां ते, बिम्बाः अर्थात् शरीराणि इत्यर्थः। अस्तु, एवं जलदाः मेघाः गुहाद्वारेषु विलम्ब्य अवलम्ब्य, गुहाद्वारान् अवलम्ब्य तत्र जवनिकाम् आचरन्ति। यदा मेघाः गृहद्वारेषु गुहाद्वारेषु भवन्ति तदा तत्र प्रकाशस्य प्रवेशः न सञ्जायते। गुहासु प्रकाश अप्रवेशादेव तासां नवोढानां स्त्रीणां लज्जा अपि न भवति, अतिशयेन लज्जा न भवति इत्यर्थः। अत्र परिणामाख्यः अलङ्कारः विद्यते इति तु मल्लिनाथस्य अपि च विवरणकारस्य उभयोरपि मतं विद्यते। तथैव विवरणकाराः तथा प्रकाशिकाकाराः उभौ अपि अत्र समाधिराख्यः अलङ्कारः व्यज्यते, व्यञ्जनया प्रतिभाति इत्यपि अकथयताम्। तत्र समाधिः सुकरं कार्यं कारणान्तरयोगतः इति काव्यप्रकाशे तस्य समाधि अलङ्कारस्य लक्षणं विहितं। तेन प्रकारेण अत्र समाधिरलङ्कारः व्यज्यते, ध्वन्यते इति तैः कथितं। वस्तुतः अत्र तु जलदानामपि कथं मानवानां देवयोनीनां प्रकृतेश्च समावेशः, संवादः, संयोगः, सहयोगश्च कथं वा हिमालये विद्यते इति तु अत्र प्रतिभाति। सर्वदापि वयं कथयामः यत् हिमालयो नाम देवभूमिः इति। पितुः प्रदेशास्तव देवभूमयः इति स्वयमेव वक्ष्यति कालिदासः। अस्तु, किन्तु किमर्थं देवभूमिः अस्माभिरध्येतव्या?
स्यात् खलु देवभूमिः अस्माकं कृते किं तेन कार्येण इति चेत् न देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इति यज्ञमयजीवनस्य सूत्रं खलु उपन्यस्तं श्रीकृष्णेन गीतायां। तत्र देवानां मनुष्याणां च परस्परसम्भावनम् आवश्यकं विद्यते। देवान् भावयतानेन अनेन यज्ञेन देवान् भावयत ते देवा भावयन्तु वः तेऽपि देवाः युष्मान् भावयन्तु परस्परं भावयन्तः इत्थं प्रकारेण मिथः भावनां कृत्वा भावयन्तः श्रेयः परमवाप्स्यथ परमं श्रेयः वाप्स्यथ श्रेयः मोक्षम् इत्यर्थः। तस्मात् मोक्षद्वारं कथं हिमालयः सञ्जायते इति चेत् तत्र देवतानां निवासः विद्यते। तादृशं निवासभूतं हिमालयं सदा भावयन्तो ये मनुष्याः भवन्ति यदा वयं भावयामः यत् हिमालयः अर्थात् देवतात्मा। सर्वमिदं युक्तियुक्तं प्रतिपादितं कालिदासेन। प्रथमे श्लोके यत्तेन कथितं हिमालयो नाम नगाधिराजः देवतात्मा अस्त्युत्तरस्यां दिशि देवतात्मा इति यत्कथितं तं देवतात्मात्वम् अत्र दृढयति कालिदासः श्लोकेषु। येषु 16 श्लोकेषु कालिदासः तस्य देवतात्वं नगाधिराजत्वम् उभयमपि दृढयति। देवतात्मत्वेन किं सञ्जायते इति चेत् तस्य भावनायाम् आनुकूल्यता भवति इत्यर्थः। देवमयत्वात् हिमालयस्य देवमयत्वात् यदा वयं तं हिमालयं भावयामः तदा देवानपि भावयामः। देवान् भावयितुं सौलभ्यं सञ्जायते इत्यर्थः। देवानां मनुष्याणां च परस्परभावनायां सत्यां श्रेयः परमं श्रेयः सञ्जायते इति गीताचार्योक्तत्वात् अनेन प्रकारेण अत्र क्वचित् द्रष्टव्यम् इति प्रतिभाति। अस्तु तावत् अग्रे सरामः। भागीरथी निर्झरसीकराणां वोढामुहुः कम्पितदेवदारुः यद्वायुरन्विष्टमृगैः किरातैः आसेव्यते भिन्नशिखण्डिबर्हः। भागीरथी निर्झरसीकराणां वोढा मुहुः कम्पितदेवदारुः यद्वायुः अन्विष्टमृगैः किरातैः आसेव्यते भिन्नशिखण्डिबर्हः। अत्र क्वचित् पाठान्तरमपि विद्यते भिन्नशिखण्डिबर्हैः इति, किन्तु न तावद् मल्लिनाथः नारायणः अरुणगिरिनाथो वा अमुं पाठं स्वीकरोति, तस्मात् भिन्नशिखण्डिबर्हः इत्येव पाठः साधीयान् इति निर्णेतव्यः। अस्तु, यद्वायुः यदीयो वायुः अर्थात् हिमालये वात्यमानो वायुः चल्यमानो वायुः हिमालये सः कीदृशः इति चेत् अन्विष्टमृगैः किरातैः आसेव्यते। हिमालयस्य वायुः कैः सेव्यते इति चेत् अन्विष्टमृगैः किरातैः सेव्यते। सर्वैरपि सेव्यते, ऋषिमुनिभिरपि सेव्यते, किन्तु अत्र विशिष्य किरातैः सेव्यते इति कथितं। किमर्थं तेषां विशेषतया सेवनं कविना प्रतिपादितम् इति चेत् ते श्रान्ताः खलु, अन्विष्टमृगाः सन्ति, तस्मात् ते श्रान्ताः। तस्मात् तेषां विश्रान्तिप्रदानार्थं हिमालये यः वायुः प्रवहति सोऽपि कथम् अस्ति इति जिज्ञासायाम् अन्यत् सर्वं वायोः विशेषणत्वेन प्रतिपादितं। भागीरथी निर्झरसीकराणां वोढा यद्वायुः मुहुः कम्पितदेवदारुः यद्वायुः भिन्नशिखण्डिबर्हश्च यद्वायुः सः तादृशः वायुः हिमालयस्य वायुः वातः किरातैः कीदृशैः किरातैः अन्विष्टमृगैः किरातैः आसेव्यते स्वीक्रियते इत्यर्थः। अन्विष्टाः मृगाः यैः तैः अन्विष्टमृगैः, मृगाणाम् अन्वेषणं तैः विहितं कृतं, स्वपोषणाय मृगाणाम् अन्वेषणं तैः विहितं। तत्र ते श्रान्ताः सञ्जाताः, तच्छ्रान्तिपरिहाराय ते हिमालये यदा क्वचित् उपविशन्ति तदा हिमालये वात्यमानो वायुः तान् सुखयति इत्यर्थः। कीदृशः सः वायुः, कथं वा तस्मिन् वायौ सुखकरणसामर्थ्यं विद्यते इति चेत् यतोहि सः भागीरथी निर्झरसीकराणां वोढा वाहकः भवति, प्रापकः भवति। कस्य प्रापको भवति? भागीरथ्याः अर्थात् गङ्गायाः
प्रवाहे, निर्झरे अर्थात प्रवाहे, भागीरथी निर्झरे अर्थात गंगा प्रवाहे, सीकरः, सीकराः अर्थात अम्बुकणाः, जलकणाः इत्यर्थः। सीकरोऽम्बुकणस्मृतः इति अमरकोशः। तस्मात् यदा एतादृशः वायुः वाति तदा सः गंगायां, गंगाप्रवाहे विद्यमानान् जलकणान् आनीय वाति। तस्मात् तत्र शैत्यं विद्यते। विश्रान्तिपरिहाराय शैत्यम् आवश्यकं खलु। ये श्रान्ताः भवन्ति तेषां परिहाराय, श्रान्तपरिहाराय तत्र शैत्यम् आवश्यकं विद्यते। तच्च शैत्यं हिमालयस्य वायुः प्रददाति। कथं प्रददाति? स्वकीयं तु नास्ति तस्य समीपे इति चेत् सत्यं, किन्तु भागीरथी विद्यते खलु। भागीरथ्याः जन्मभूः हिमालयः। तस्मात् भागीरथी निर्झरे, गङ्गाप्रवाहे यानि शीतयुक्तानि अम्बुकणानि सन्ति तेषाम् अम्बुकणानां वोढा, वाहकः, प्रापकः अयं वायुः भवति। अपि च अन्यः कीदृशः अयं वायुः इति चेत् मुहुः कम्पितदेवदारुः। न केवलं शैत्यमावहति अयं वायुः, अपि तु सौरभ्यमपि आवहति, सौगन्ध्यमपि, सुगन्धतामपि आनीयति। कथं? कम्पितदेवदारुः। मुहुः पुनः पुनः देवदारुवृक्षमयं कम्प्य विकम्प्य कम्पयित्वा तेन देवदारुवृक्षेण यः सुगन्धः आयाति तं सुगन्धमपि स्वेन साकम् आनीयतान् विश्राम्यति इत्यर्थः। अत्र शैत्यं प्रतिपादितं, सौगन्ध्यं प्रतिपादितम्, अपि च सम्प्रति अस्य वायोः मान्द्यमपि प्रतिपादयति। कथम् इति चेत् भिन्नशिखण्डिबर्हः। यदा अयं वायुर्वाति तदा शिखण्डीनाम् अर्थात् मयूराणां बर्हाः, पिच्छाः ते भिन्नाः भवन्ति, पतन्ति इत्यर्थः। तेषां पतने वायोः दार्ढ्यमपि प्रतीयते, तस्य मान्द्यमपि प्रतीयते। इत्थं प्रकारेण अत्र वायोः विशेषणत्रयोपन्यासेन हिमालये वात्यमानो वायुः शीतो भवति, सुगन्धितो भवति, मन्दश्च भवति इति प्रतिपादितम्। अत्र कश्चन विशेषः विवरणकारैः प्रदत्तः। तैः अन्तिमे वाक्ये कथितं विवरणे अत्र तमः प्रकृतीनां मृगवधलालसानां किरातानामपि, ये मृगान् संहर्तुम् इच्छन्ति तेषां किरातानामपि अत्र गङ्गाजलसेवनप्रतिपादनं कृतं कालिदासेन। तेन प्रारब्धभोगक्षये तत्रत्यानां मुक्तिरेव ध्वन्यते इति कथितम्। यस्माद् हेतोः अयं हिमालयः देवभूमिर्विद्यते, यस्माच्च हेतोः मुक्तिप्रदायिनी साक्षात् भगवती गङ्गा तत्र प्रभवति च, तस्माद् हिमालयः सहजतया एव मुक्तिप्रदायकः अस्ति इति विद्यते। तस्माद् अत्र एवं यद्व्याख्यानं कृतं तैः तत्तु तावद् विचारणीयम् अस्ति इति चिन्तनीयम्। अपि तु अत्र सर्वत्रापि अधिराजत्वं, नगाधिराजत्वं कथं, पर्वतानाम् अधिराजत्वं हिमालयस्य कथं सञ्जायते इति प्रतिपादयति कालिदासः। तथैव तस्य देवतात्मत्वं कथं विद्यते इति प्रतिपादयति इति अवगन्तव्यम् इति उक्त्वा विरमामि। धन्यवादाः।